हरिः ओम श्री गुरुभ्यो नमः. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. श्रीमन्नारायणीयं दशकं 35 श्लोका 9. वाल्मीकेः त्वत् सुत उद्गापित त्वत् सुत उद्गापित त्वत्सुतोद्गापित त्वत्सुतोद्गापित मधुरकृतेः आज्ञया मधुरकृतेः आज्ञया मधुरकृतेराज्ञया मधुरकृतेराज्ञया यज्ञवाटे वाल्मीकेस्त्वत्सुतोद्गापितमधुरकृतेराज्ञया यज्ञवाटे वाल्मीकेस्त्वत्सुतोद्गापितमधुरकृतेराज्ञया यज्ञवाटे सीतां त्वयि आप्तुकामे सीतां त्वयि आप्तुकामे सीतां त्वय्याप्तुकामे सीतां त्वय्याप्तुकामे क्षितिम् अविशत् असौ क्षितिम् अविशत् असौ क्षितिमविशदसौ क्षितिमविशदसौ त्वं च काल अर्थितः अभूः काल अर्थितः अभूः कालार्थितो भूः कालार्थितो भूः सीतां त्वय्याप्तुकामे क्षितिमविशदसौ त्वं च कालार्थितो भूः सीतां त्वय्याप्तुकामे क्षितिमविशदसौ त्वं च कालार्थितो भूः वाल्मीकेस्त्वत्सुतोद्गापितमधुरकृतेराज्ञया यज्ञवाटे सीतां त्वय्याप्तुकामे क्षितिमविशदसौ त्वं च कालार्थितो भूः वाल्मीकेस्त्वत्सुतोद्गापितमधुरकृतेराज्ञया यज्ञवाटे सीतां त्वय्याप्तुकामे क्षितिमविशदसौ त्वं च कालार्थितो भूः हेतोः सौमित्रिघाती स्वयं अथ सरयूमग्न हेतो सौमित्रिघाती स्वयमथ सरयूमग्न हेतोः सौमित्रिघाती स्वयमथ सरयूमग्न निःशेषमृत्यैः हेतोः सौमित्रिघाती स्वयमथ सरयूमग्न निःशेषमृत्यैः हेतोः सौमित्रिघाती स्वयमथ सरयूमग्न निःशेषमृत्यैः साकं नाकं प्रयातः निजपदम् अगमः देव वैकुण्ठम् आद्यम् निजपदमगमः देव वैकुण्ठमाद्यम् साकं नाकं प्रयातो निजपदमगमो देव वैकुण्ठमाद्यम् साकं नाकं प्रयातो निजपदमगमो देव वैकुण्ठमाद्यम् हेतोः सौमित्रिघाती स्वयमथ सरयूमग्न निःशेषमृत्यैः
साकं नाकं प्रयातो निजपदमगमो देववैकुण्ठमाद्यम् हेतोः सौमित्रिघाती स्वयमथ सरयुमग्ननिःशेषमृत्यैः साकं नाकं प्रयातो निजपदमगमो देववैकुण्ठमाद्यम् वाल्मीकेस्त्वत्सुतोद्गापितमधुरकृतेराज्ञया यज्ञवाटे सीतां त्वय्याप्तुकामे क्षितिमविशदसौ त्वं च कालार्थितो भूः हेतोः सौमित्रिघाती स्वयमथ सरयुमग्ननिःशेषमृत्यैः साकं नाकं प्रयातो निजपदमगमो देववैकुण्ठमाद्यम् वाल्मीकेस्त्वत्सुतोद्गापितमधुरकृतेराज्ञया यज्ञवाटे सीतां त्वय्याप्तुकामे क्षितिमविशदसौ त्वं च कालार्थितो भूः हेतोः सौमित्रिघाती स्वयमथ सरयुमग्ननिःशेषमृत्यैः साकं नाकं प्रयातो निजपदमगमो देववैकुण्ठमाद्यम् वाल्मीकेस्त्वत्सुतोद्गापितमधुरकृतेराज्ञया यज्ञवाटे सीतां त्वय्याप्तुकामे क्षितिमविशदसौ त्वं च कालार्थितो भूः हेतो सौमित्रिघाती स्वयमथ सरयुमग्ननिःशेषमृत्यैः साकं नाकं प्रयातो निजपदमगमो देववैकुण्ठमाद्यम् वाल्मीकेस्त्वत्सुतोद्गापितमधुरकृतेराज्ञया यज्ञवाटे सीतां त्वय्याप्तुकामे क्षितिमविशदसौ त्वं च कालार्थितो भूः हेतोः सौमित्रिघाती स्वयमथ सरयुमग्ननिःशेषमृत्यैः साकं नाकं प्रयातो निजपदमगमो देववैकुण्ठमाद्यम् वाल्मीकेस्त्वत्सुतोद्गापितमधुरकृतेराज्ञया यज्ञवाटे सीतां त्वय्याप्तुकामे क्षितिमविशदसौ त्वं च कालार्थितो भूः हेतोः सौमित्रिघाती स्वयमथ सरयुमग्ननिःशेषमृत्यैः साकं नाकं प्रयातो निजपदमगमो देववैकुण्ठमाद्यम्